अन्नपूर्णा कवचम् द्वात्रिंशद्वर्णमन्त्रोऽयं शङ्करप्रतिभाषितः। अन्नपूर्णा महाविद्या सर्वमन्त्रोत्तमोत्तमा। पूर्वमुत्तरमुच्चार्य सम्पुटीकरणमुत्तमं। स्तोत्रमन्त्रस्य ऋषिर्ब्रह्मा छन्दो त्रिष्टुबुधा ह्यतः। देवता अन्नपूर्णा च हीं बीजमम्बिका स्मृता। स्वाहा शक्तिरिति ज्ञेयं भगवति कीलिकं मतत्। धर्मार्थकाममोक्षेषु विनियोगबुधाह्यतः। ॐ ह्रीं भगवती माहेश्वरी अन्नपूर्णायै स्वाहा। सप्तार्णवमनुष्याणां जपमन्त्रः समाहितः। अन्नपूर्णे इमं मन्त्रं मनुसप्तदशाक्षरं। सर्वसम्पत्प्रदो नित्यं सर्वविश्वकरी तथा भुवनेश्वरीति विख्याता। सर्वाभीष्टं प्रयच्छति क्लेयमिति ज्ञेयमोङ्कारक्षररूपिणी। कान्तिपुष्टिधनारोग्य यशांसि लभते श्रियम्। अस्मिन् मन्त्रे रतो नित्यं वशयेदखिलं जगत्। अङ्गन्यासः ॐ अस्य श्री अन्नपूर्णमाला मन्त्रस्य ब्रह्मा ऋषये नमः शिरसि। ॐ अन्नपूर्णा देवतायै नमः हृदये। ॐ ह्रीं बीजाय नाभौ। ॐ स्वाहा शक्तये नमः पादयोः। ॐ धर्मार्थकाममोक्षेषु विनियोगाय नमः सर्वाङ्गे। करन्यासः ॐ हां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ हूं मध्यमाभ्यां नमः। ॐ हैं अनामिकाभ्यां नमः। ॐ ह्रीं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः ॐ ह्रां हृदयाय नमः। ॐ ह्रीं शिरसे स्वाहा। ॐ इह शिखायै वषट्। ॐ हैं कवचाय हुं। ॐ हौं नेत्रत्रयाय वौषट्। ॐ ह्रः अस्राय फट्। ध्यानं रक्तां नवचन्द्रचूडाम् अन्नप्रदां निरतां स्तनभारणं रां। नृत्यन्तमिदु सकलाभरणं विलोक्य ह्रष्टां भजे भगवतीं भवदुःखहन्त्रीं। मालामन्त्रः ॐ ऐं ह्रीं श्रीं क्लीं नमो भगवति माहेश्वरि अन्नपूर्णे ममाभिलषतमन्नं देहि स्वाहा। ॐ ऐं ह्रीं श्रीं क्लीं मन्दारकल्पहरिचन्दन पारिजातमध्ये शशाङ्कमणिमण्डित वेदि संस्थे अन्देन्दुमौलिसुललाट षडर्धनेत्रे भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यं। क्लीं श्रीं हैं ऐं ॐ ऐं ह्रीं श्रीं क्लीं केयूरहार कनकाङ्गदकर्णपूरे काञ्चीकलापमणिकान्त लसद्दुकूले दुग्धा अन्नपात्रवरकाञ्चन दर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। ॐ क्लीं श्रीं ऐं ॐ ऐं ह्रीं श्रीं क्लीं आली कदम्बपरिसेवितपार्श्वभागे शक्रादिभिर्मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीयचरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। ॐ क्लीं श्रीं ह्रीं ऐं ॐ ऐं ह्रीं श्रीं क्लीं गन्धर्वदेवऋषिनारद कौशिकात्रिव्यासाम्बरीश कलशोद्भव कश्यपाद्याः भक्त्या स्तुवन्ति निगमागम सूक्त मन्त्रेर्भिक्षा प्रदेहि गिरिजे क्षुदिताय मह्यं। क्लीं ॐ श्रीं ह्रीं ऐं ॐ ऐं ह्रीं श्रीं क्लीं लीलावचांसि तव देवी मृगादिवेदाः सृष्टादिकर्मरचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यं भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यं। क्लीं श्रीं ह्रीं ऐं ॐ ऐं ह्रीं श्रीं क्लीं शब्दात्मिके शशिकलाभरणददेहे शम्भो रुरस्थलनिकेतननित्यवासे दारिद्र्यदुःखभयहारिणिका त्वदन्या भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यं। क्लीं श्रीं ऐं ॐ ऐं ह्रीं श्रीं क्लीं सन्ध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वदासी पितृदेवगणातिहन्त्री जायासुताः परिजनाति योन्नकामाः भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यं। क्लीं श्रीं ह्रीं ऐं ॐ ऐं ह्रीं श्रीं क्लीं सबक्तकल्पलतिके भुवनं कवन्दे भूतेश
ह्यत्कमलामग्रकुचाङ्गभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे मां भिक्षां प्रदेहि गिरिजे च्युदिताय मह्यं क्लीं श्रीं ह्रीं ऐं ॐ ऐं ह्रीं श्रीं क्लीं अम्ब त्वदीयचरणाम्बुजसष्ट्रयेण ब्रह्मादयो अप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि पादारविन्दे भिक्षां प्रदेहि गिरिजे कुच्युदिताय मह्यं क्लीं श्रीं ह्रीं ऐं ॐ ऐं ह्रीं श्रीं क्लीं एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रं कामाक्षि रक्षितजगत् त्रितयेन पूर्णे भिक्षां प्रदेहि गिरिजे चुदिताय मह्यं क्लीं श्रीं ह्रीं ऐं ॐ ऐं ह्रीं श्रीं क्लीं भक्त्या पठन्ति गिरिजादशकं प्रभाते मोक्षार्थिनो बहुजनाः प्रतितान्नकामाः प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि क्लीं श्रीं ह्रीं ऐं इति श्रीशङ्कराचार्यविरचितम् अन्नपूर्णाकवचं समाप्तम्।